यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यम् ग्रीष्मयुध्मः शरद्भविः सप्तास्यासन् परिधयः 3 समिधः कृताः देवा यज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अजयन्ता साध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः संभृतं वृषदाज्यं पशुगुंस्थागुंश्चक्रे वायव्यान् आरण्याग्राम्यांश्च ये तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जिज्ञिरे छन्दागिंसि जिज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त